संदर्शित स्वात्म सुखा बोधे जनस्य ये नामुलिकाय माने संसार मोहयांगे मरीय हृदया से स्वर्षी च जलिदं च तेजः नभस्य शब्दं मकरासमेव कुर्वन्तु सर्वे च सुप्रभातम् कुर्वन्तु सर्वे च सुप्रभातम् लोकेश चैतन्यमयादिकेनो श्रीकान्त विष्णो भवदाद्यैव प्रातः समुत्थाय तव प्रियार्थम् संसार पराशरात्मजं वन्दे शुकतातं तपोनिधिं
व्यासाय विष्णु रूपाय व्यास रूपाय विष्णवे नमो वै ब्रह्म निधये वासिष्ठाय नमो नमः अधिकाराय शुद्धाय नित्याय परमात्मने सदैक रूप रूपाय विष्णवे सर्वचिष्णवे यस्य स्मरण मात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभ विष्णवे ज्ञानम् क्षीरोदन्वत् प्रदेशे शुचिमणिल सत्सरिकते मौक्तिकानां मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरगभ्रैर्वरिविरचितैर्मुक्तपीयूषवर्षैः आनन्दीयः पुनीयादरलगदाः शङ्खपाणिर्मुकुन्दः सोः पादौ यस्य नाभिर्व्यसृणश्चन्द्रसूर्यौजमेत्रे कर्णाभाषा अन्तस्थं यस्य विश्वं सुरनरकततो भोगिगन्धर्वदैत्यैः चित्रं रम्यतेतं त्रिभुवनमकुशं विष्णुमीशं नमामि शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायकाक्षं विष्णुं वन्दे सर्वलोकैकनाथम् सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुवेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमङ्गुलश्यामम् आयताक्षमलङ्कृतम् चन्द्रानम् चतुर्बाहुम् श्रीमत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये ॐ नमो भगवते वासुदेवाय ॐ श्रीकृष्णाय परस्मै ब्रह्मणे नमः ॐ विश्वस्मै नमः विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभिर्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्तानुर्भूतादिर्विहितव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयं भूशम्भुरादित्यः पुष्कराक्षो महास्वरः अनादिनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभोऽलर्प्रभुः विश्वकर्मा मनुस्पष्टास्तविष्टस्तवितोऽसुभः अग्राह्यः शाश्वतकृष्णो लोहिताक्षप्रदर्दनः प्रभूतस्त्रिकबुद्ध्यामः पवित्रम् मङ्गलपरम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराकर्षकृतज्ञकृतिरात्मवान् सुरेशशरण
विश्वरेका प्रजाभवः अहसंवत्सरो व्यालप्रत्ययसर्वदर्शनः अजसर्वेश्वरसिद्धसिद्धिसर्वारिरक्षितः विशालमपि रमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमदा सत्यसम्मितः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो वंशिरा बभ्रुर्विश्वयो निःशुचिश्रवाः अमृतशाश्वतस्तानुर्वरारोगो महातपाः सर्वकः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविक्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः राजिष्वर्भोजनं भोक्ता सदिष्वर्जगदादिजः अनयो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघशुचिरूचितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो वधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाकृतिः अनिर्देश्य वपुश्रीमानवे आत्मा महादृग् महेश्वासो मही भक्ता श्रीनिवासस्वराम्पतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतमा पद्मनाभः प्रजापतिः अमृतिः सर्वदृक्सिंहः सन्धाता सन्धिमा स्थिरः अजो दुर्मशनः शास्ता विश्रुतात्मा सुरारिवा गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिर्दारधी अग्रणी ब्राह्मणी श्रीमान् न्यायो नेता समीरणः सहस्रगूढा विश्वात्मा सहस्राक्षः सहस्रपाद् आवर्तनो निवृत्तात्मा संवृतः संप्रवर्तनः अहः संवर्तको वह्निरणयो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभृद्विश्वभुक्विभुः सत्कर्ता सत्कृतः साधु जन्मनारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टशिष्टभिच्युतिः सिद्धार्थसिद्धसङ्कल्पसिद्धिदसिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषवर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्भरो वाग्मी महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपश्रिविष्टप्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशूर्भवो मानुषशबिन्दुसुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृत्कान्तः कामकामप्रदप्रभुः युगादिकृत्युगावर्तो नैकमायो महाशरः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्तजित् इष्टो विशिष्टश्रिष्टेष्टश्चिखण्डीरंशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणगोपासपानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारशूरशौर्जनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भशरीरवृत् महर्भिर्दो वृद्धात्मा महाक्षोगर्भध्वजः अतुलशरभो भीमः समयज्ञो हवनिर्भरिः सर्वलक्षणलक्षण्यो लक्ष्मीवांसमिति जयः वीक्षरो योगितो मार्गो हेतुर्दामोदरः सः
मही हरो महाभागो वेगवान निदाशनम उद्भवक्षो भणो देव श्री गर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता जगलोकुः व्यवसायो व्यवस्थान संस्थान स्थान ध्रुवः परर्थिः परः स्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मातो नेयो नयो नयः वीरशक्तिमतांशेषो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषः प्राणः प्राणदर्पणवपृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतुसुदर्शनकालः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्ताणुप्रमाणम् बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्ठो भूधर्मयुगो महामहः नक्षत्रवेनिर्नक्षत्रे क्षमक्षामः समीहनः यज्ञ इच्छ्यो महेश्वश्च क्रतुःसत्रम् सताम्बलिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुभदः सुहृत् मनोहरोचितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्सी रत्नगर्भो नरेश्वरः धर्मगुद्धर्मकृद्धर्मी सदसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विवादा कृतलक्षणः तपस्विनेविस्सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपदीर्गोक्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमको मृतपः सोमः पुरुचित् पुरुसत्तमः विनयोजय सत्यसन्धो दाशार्थः सात्वताम्बरिः जीवो विनयिता साक्षी मुकुन्दो धृतविक्रमः अम्भो निधिरनन्तात्मा महोदतिशयोन्नतः अजो महारः स्वाभाग्योजिता मित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिकपिलाचार्य कृतज्ञो मेधीपतिः त्रिपदस्थितशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणकनकाङ्गी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः मेधास्वाङ्गोचितकृष्णो दृढः सङ्कर्षणोचुतः वर्णो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दि वनमाली हरायुधः आदित्यो ज्योतिरादित्यः सरिष्वृङ्गनिसत्तमः सुधन्वा अण्डपरशुद्धारुणो द्रविणप्रदः दिविस्पृक् सर्वदिव्यासो वाचस्पतिरयोनिजः त्रिसामासामगस्सामनिर्वाणम् भेषजम् कृषक् सन्न्यासकृच्छमश्रान्तो निष्ठा शान्तिपरायणम् शुभाङ्गश्रान्तिदस्रष्टा गोधर्कुवलेशयः गोपितो गोपतिर्गोक्ता वृषभाक्षो वृषप्रियः अनिवर्तीर्यवृत्तात्मा संक्षेपाक्षेपमिच्छिवः श्रीमत्समक्षा श्रीवास श्रीपति श्रीमदाम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीभावनः श्रीधर श्रीधर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वन्तश्रतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशश्चाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रजः प्रद्युम्नो मितविक्रमः कालनेमिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहावलिः कामदेवः कामपालः कामी कान्तकृतावहः अनिर्देश्य वपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म
ब्रह्म विवर्धन ब्रह्म विद्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रिय महाक्रमो महाकर्मा महातेजा महोरव महाक्रतुर्महायज्ञ महायज्ञो महाहवि सव्यस्तव प्रियस्तोत्र स्तुतिस्तोतारण प्रिय पूर्ण पूरयिता पुण्य पुण्यकीर्तिरनामय परोजवस्तीर्थकरो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सत्कृतिस्सत्कृतिस्सत्का सद्भूतिस्सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयात्मनः भूताकाशो वासुदेवः सर्वासुरयो नरः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिश्चतानः एकोनैकः समकर्त्र्यं यत्तत्परमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराहश्चन्दनाङ्गरी वीरहाविषमशून्यो भृताशीलचलश्चलः अमानीमानरो मान्यो लोकस्वामीन्द्रलोकधृ सुमेधामेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्विधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो वराहजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेगविवेकवान् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिवान् शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्कोवाचसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववाहीश्वरेश्वरः महाकृतो महाकर्तो महाभूतो महारिः कुलः कुन्दरः कुन्दः पर्जन्यः पावनो निरः अमृताशो मृतबहुः सर्वज्ञः सर्वतोभः सुलभः सुप्रदः सिद्धः शत्रुजिच्छत्रुतापनः व्यक्रोधोरुम्भरोश्वत्थश्चारुरात्रनिषूदनः सहस्राचिः सप्तजिह्वः सप्तैहा सप्तवाहनः अमूर्यो भयकृद्भयनाशनः अनिर्गृहकृशस्थूलो गुणभिन्निर्गुणो महान् अधुतस्वरुतस्वास्य प्रापंशो वंशवर्धनः भारतृत्पतितो योगी योगीशः सर्वपामरः आश्रमश्रवणक्षामः सुवर्णो वायुवाहनः धनुर्भरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसमो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्गोधप्रियतृप्रीतिवर्धनः विहाय सकति ज्योतिः सुरुचिर्कुत भुक्तिभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भुक्भोक्ता सुकरो नैकजोग्रजः अनिर्विण्णः सदा वर्षी लोकाधिष्ठायमद्भुतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिरः स्वस्ति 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 दक्षिणः अरौद्र कुण्डली चक्री विक्रम युर्जितशासनः शब्दादिकशब्दसः शिशिरश्चर्वरीकरः अक्रूरप्रेषदो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिमा पुण्यो दुःस्वप्नाशनः वीरभारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्दश्रीजितमन्युर्भयावहः चतुरश्लोकवीरात्मा विदिशो व्याधिशोदिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रचातरः ऊर्ध्वकः सत्पथाचारः
प्रमाणं प्राणनिलय प्राणमित्राण जीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युचरादिवः भूर्भुवस्वस्तरुस्तारस्सविता प्रतिपामः यज्ञो यज्ञपदिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञभृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तभृत्यज्ञभुष्यम् अन्नमन्नादयेव च आत्मयोनिस्वयं जातो वैखानः सामकायिनः देवमीनन्दनः स्रष्टा श्रीशत्पापनाशनः शङ्खभृन्नन्तकीचक्री शान्तधन्वावराधनः कथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः यदक्षरपदभ्रष्टम् मात्राहीनम् तु यद्भवेत् तत्सर्वम् क्षम्यताम् देव नारायणमुस्तुते अन्यथा शरणम् नास्ति त्वमेव शरणम् मम तस्मात्कारुण्यभावेन रक्ष रक्ष महाप्रभो. यं ब्रह्मा वरुणेन्द्ररुद्रवरुतः सुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सावकाः ध्यानावस्थितद्वतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं नरिदुःसुरासुरगणा देवाय तस्मै नमः ॐ श्रीपरमात्मने नमः अथ षष्ठोऽध्यायः श्रीभगवानुवाच अनाश्रितकर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर् न चाप्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डवं न ह्यसन्न्यस्य सङ्कल्पो योगी भवति कश्चन आरुक्षोर्मुनेर्योगं कर्मकारणम् उच्यते योगारूढस्य तस्यैव शमत्कारणमुच्यते यदा हीर्यार्थेषु न कर्मस्वरुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेणात्मनात्मानं नापानमवसादये आत्मैव ह्यात्मनो आत्मैव विभुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मनाचितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा उच्यते योगी समरोष्टाश्वकाञ्चनः सुहृन्मित्रायुदासीन मध्यस्थद्वेष्यबद्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी रतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं शैलाचिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियप्रियः
उपविश्यासने युज्यात् योगमात्मविशुद्धये सहिंकाय शिरोग्रीवं धारयन् अचलं स्थिरः संप्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्मा विगतभीः ब्रह्मचारी प्रतिष्ठितः मनः संयम्य मच्चित्तो युक्तासीतमत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्रतस्तु योगोऽस्ति न चैकान्तमनश्रतः न चापि स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो मेकटेशोपमास्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि दृश्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यतेनाधिकं ततः यस्मिं स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोग वियोगं योगसंहितं स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वानशेषतः मनसैरेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमे बुद्ध्या धृतिगृहीतया आत्मसंसम्मनं कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत् प्रशान्तमनसंह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मने वीक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्त्वमन्यो मां भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौदम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो महः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण
पावोरिव सुदुष्करम् श्री भगवान् उवाच असंशयम् महाबाहो मनो दुर्निग्रहम् चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगो दुष्प्रायति मे मतिः पश्यात्मना तु यतता शक्यो वाप्तुमुपायतः योगाचरितमानसः अप्राप्य योगसंसिद्धिं तां गतिं कृष्ण गच्छति कच्छिन्नो भगविभ्रष्टः छिन्नाभ्यमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणपति एकनमे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य चेत्तायुपपद्यते श्रीभगवानुवाच पार्थनैदेहनामुद्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समा शुचीनां श्रीमतां देहे योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृशम् तत्रतम् बुद्धिसंयोगम् लभते पौर्वदेहितम् यतते च ततो भूयः संसिद्धौ गुरुनन्दन पूर्वाभ्यासेन तेनैव क्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादि वर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध किल्बिषः अनेकजन्म संसिद्धः ततो याति परां गतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः अथ सप्तमोऽध्यायः श्रीभगवानुवाच मया सक्तमना पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथाज्ञास्यसि तच्छृणु ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यज्ञात्वा नेह भूयो यत् ज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद् यतति सिद्धये यतनामपि सिद्धानां पश्चिन्मां वेत्ति तत्त्वतः भूमिरापोदयो वायुः कं मनो बुद्धिरेव च अहङ्कार इतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमिदस्मन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो य एतं धारये जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवप्रलयस्तथा
अत्तः परवरं नान्यद् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतम् सूत्रे मणिगणाइव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दध्ये पौरुषं दृशु पुण्यो गन्धपृथिव्यां च तेजश्चास्मिन् भावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्वि नामहम् बलं बलवतां चाहं कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतश्रमः ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि लद्वहं तेषु ते वै विभिर्गुणमये भावैः एभिः सर्वमिदं जगत् मोहिदं नाभिजानाति मामेभ्यः परमव्ययम् नैवैषा गुणमयी मम माया प्रत्यया मामेव ये प्रवर्ध्यन्ते मायानेतां तरन्ति ते न मां दुष्कृतिनो गूढाः प्रपद्यन्ते नराधमाः मायया परतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोऽत्यर्थम् अहं स च मम प्रियः उदाराः सर्व एवैके ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मासु दुर्लभः कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्ते न्यदेवताः तं तं नियममास्थाय प्रकृत्यायता स्वया यो यो यां यां तं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततत्कामान् मयैव विहितान्वितान् अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नम् मन्यन्ते मामबुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमायासमावृतः मूढोऽयं नाभिजानाति द्रोहो मामजमव्ययम् वेदाहं समधीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेदन कश्चन इच्छाद्वेषसमुद्धेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्वे यान्ति परन्तप येषां द्वन्द्वगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता ब्रह्मजन्म।
ते मां दृढव्रताः जरामरणमोक्षाय अध्यात्मं कर्म चाखिलं साधि भूताधिदैवं मां साधि यज्ञं च ये विदुः प्रलाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोः नाम सप्तमोऽध्यायः अथ अष्टमोऽध्यायः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मम् किं कर्म पुरुषोत्तमम् अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोऽत्र प्रेहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्मपरमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गकर्मसंहितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बर अन्तकाले च मामेव स्मरन्मुक्त्वा करे वरम् प्रयाति समद्भावम् याति नास्यत्र संशयः यं यं वापि स्मरन् भावम् यजत्यन्ते कलेवरम् तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनोबुद्धिः मामेवैष्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थान् चिन्तयन् कविं पुराणमनुशासितारम् अणोरणीयां समनुस्मरेत्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सकं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरावाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृदि विरुध्य च बोध्याभायात्मनः प्राणम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति त्यजन्देवम् स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्म भुवनाल्लोकाः पुनरापत्तिरोऽर्जुना मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां हेहोरात्रविदोच
दैवाव्यक्तसंज्ञके भूतग्रामस्सैवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमेव शक्मार्थ प्रभवत्यह रागमे परस्तस्मात्तु भावोन्यो अव्यक्तो व्यक्ता सनातनः यस्स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्भामपरमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं तदं यत्र काले त्वरावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्म ब्रह्मविदो जनाः भूमौ रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चान्द्रवसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतीह्येते जगतः शाश्वते मते एकयाध्यनावृत्तिम् अन्यया वर्तते पुनः नैके स्मृतिमपार्थजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपःसु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः एवं शास्त्रं देवकी पुत्रगीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि कर्माप्येकं तस्य देवस्य सेवा श्रीकृष्णं योगिवर्यम् प्रियजनसुकरम् गोपिकानन्दकण्डम् गोपिकानन्दकण्डम् गीता मुक्तस्वभावम् उद्धमुक्तस्वभावम् पार्थं खिन्नं प्रवश्य भक्तिवश्यं स्मराणि
स्वमृतमस्मि द्रविणं स
स्वर्चसम् सुमेधामितोषितः इति कृष्णं गोर्वेदाद् वचनम्। ओम शांति शांति शांति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। ॐ आप्यायन्तु महाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम् माहं ब्रह्मनिरा मुमुक्षुर्वै